अधि उपसर्ग का तो यह अर्थः तत्समानार्थकः यह अन्यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद कर्मत्वं तस्मिन् कर्मणि तस्य कर्मणः यदा शेषत्वेन विवक्षा क्रियते तदा अनेन सूत्रेण षष्ठी विभक्ति भवति। अतएव लिखितम् एवमेव ईश धात्वर्थ क्रिया निरूपितं कर्मत्वं यत्र विद्यते तत्र तस्य कर्मणः संबंधत्वेन विवक्षायां षष्ठी एवमेव दय धात्वर्थ क्रिया निरूपितं यत्र कर्मत्वं विद्यते तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः। उदाहरणं तदेव लिखितं येषां कर्मणि शेषे षष्ठी स्यात् अर्थात येषां धातूनां यत् कर्मणि यत् कर्म येषां धातूनां यत् कर्म तस्मिन् कर्मणि शेषे षष्ठी स्यात् अर्थात तस्य कर्मणः संबंधत्वेन शेष संबंधत्वेन विवक्षायां षष्ठी विभक्तिः भवति। यथा उक्तं यथा उदाहरणं दत्तं मातुः स्मरणं तत्र अधिपूर्वक इक् स्मरणे इति धातुः विद्यते। धातुः किमस्ति धातुपाठे इक् स्मरणे तो अधिपूर्वक इक् धातुः तस्य स्मरणमर्थः तद्धातु समानार्थ तद्धात्वर्थ समानार्थकः धातुः विद्यते स्मृ इति धातुः। अतः स्मृ धात्वर्थ क्रिया निरूपितं यद् कर्मत्वम् अस्ति मातृशब्दे तस्मिन् मातृशब्दे द्वितीया विभक्तेः प्राप्तिरस्ति यानी कर्मसंज्ञायाः प्राप्तिरस्ति किन्तु तस्य कर्मणः यदा संबंधत्वेन विवक्षा क्रियते तदा अत्र षष्ठी विभक्तिः मातुः स्मरणमिति। एवमेव दय धातोः सरपिशो दयनम् तो सरपिशो दयनम् इत्यत्रापि दय धात्वर्थ क्रिया निरूपितं कर्मत्वं सरपिश पदार्थे विद्यते। अतः तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः। एवमेव उदाहरणं दत्तं ईशनम् ईश धातुः सामर्थ्ये रूपे अर्थे अतः तद्धात्वर्थ क्रिया निरूपितमपि कर्मत्वं सर्पिशः ईशनम् इत्यत्र अथवा मातुः ईशनम् अथवा मातुः दयनम् इति तो सर्वत्र कर्मणि यदा कर्मसंज्ञा तदा द्वितीया प्राप्ता भवति किंतु कर्मणः शेषत्वेन विवक्षा यदा क्रियते तदा तत्र षष्ठी विभक्तिः। अतः उदाहरणं दत्तं मातुः स्मरणं सर्पिशो दयनम् ईशनं वा। एवमेव अग्रिमं सूत्रं विद्यते क्रियः प्रतीयतने तो प्रतीयतनः किं भवति अत्र प्रतीयतन पदार्थः अवश्यमेव श्रोतव्यः प्रतीयतन पदार्थः अवश्यमेव विचारणीयः विद्यते तो प्रतीयतनः किं भवति तो यत्र एकेन गुणेन या एक द्रव्यवृत्ति यः गुणः सः गुणः अन्यतर संयोगेन गुणान्तरे परिवर्तनं भवति सः एव प्रतीयतनः या तदेव प्रतीयतनम्। पुनः श्रूयताम् एक द्रव्यवृत्ति यः गुणः सः गुणः यदि द्रव्यांतर संयोग कारणेन गुणान्तरे परिवर्तनं भवति तदा तत्र भवति प्रतीयतनः इति। यथा जलमस्ति भवतु जले यः गुणः तस्मिन् गुणे यदि काष्ठ संबंधेन परिवर्तनं जायते चेत तदा गुणाधान प्रतीयतनः जातः। एवं रीत्या इदं वक्तुं शक्यते यदि यः गुणः यद्द्रव्यवृत्ति यः गुणः द्रव्यांतर संयोगेन परिवर्तते तद परिवर्तनस्य कृते एव प्रतीयतन शब्दस्य प्रयोगः कृतः वर्तते। तो क्रिया प्रतीयतने तदेव लिखितं
प्रतीयतनो गुणाधानम, प्रतीयतनः गुणाधानम। तो गुणाधानम इत्यत्र अर्थात द्रव्यांतर संयोगेन, द्रव्यांतर संयोगेन च गुणस्य आविर्भावः भवति अतः गुणे परिवर्तनं भवति। अतः क्रियाः कर्मणि शेषे षष्ठी स्यात् गुणाधाने। क्रियाः कर्मणि कृत् धात्वर्थ क्रिया निरूपितं यत् कर्मत्वं तस्मिन् कर्मणि शेषत्व विवक्षायां षष्ठी विभक्ति भवति। कुत्र? गुणाधाने अर्थात प्रतीयतने। यथा एधः एध उदकस्य उपसकरणम, तो उपसकरणम इत्यत्र उप उपसर्गक क्री धातुः विद्यते। तो उप उपसर्गक क्री धातुः तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते कुत्र? उदके। अतः अत्र उदके कर्मत्वं प्राप्तमस्ति, किन्तु तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति उदकस्य उपस्करणम्। एधपदः एधपदम् अत्र उपात्तम् अस्मिन् वाक्ये, तत्र एधपदोपादानस्य इदमेव तात्पर्यम्। एधशब्दस्य भवति अर्थः काष्ठम्। एधशब्दः काशरूपार्थस्य वाचकः, अर्थात उदके यह गुणः आसीत् तस्मिन् गुणे एध अर्थात काष्ठ संयोगेन परिवर्तनं जातम्। सः गुणः परिवर्तितः। उदकवृत्ति जलवृत्ति यः गुणः तस्मिन् गुणे परिवर्तनम् अभवत्। किमर्थं? कथम्? एध अर्थात काष्ठ संयोगेन, अयमेव प्रतीयतनः। तो एधोदकस्य उपस्करणम्। अग्रिमं सूत्रं वर्तते यद् रुजार्थानां भाववचनानाम् अज्वरेः। किन्तु एतस्मात् सूत्रात् इदं सूत्रं व्याख्यानात् पूर्वम्, अस्य सूत्रस्य व्याख्यानात् पूर्वं कश्चन विषयः अत्र ज्ञातव्यः। तत्र भवन्तः विचारयन्तु। ज्ञो अविदर्थस्य कारणे इत्यस्मात् सूत्रात् आरभ्य क्रियाः प्रतीयतने एतत् सूत्रपर्यन्तं सर्वत्र शेष विवक्षायां षष्ठी विभक्ति कृता। ज्ञो विदर्थस्य करणे इति सूत्रादारभ्य क्रियाः प्रतीयतने इत्येतत् सूत्रपर्यन्तं कर्मणः करणस्य वा संबंध विवक्षायां षष्ठी विभक्ति साधिता। तत्र का आवश्यकता एषां सूत्राणां? यदि संबंध विवक्षायां शेषे षष्ठी संबंध विवक्षायां षष्ठी एव अभीष्टा, षष्ठी एव इष्टा विद्यते, तदा नास्ति एतेषां सूत्राणां प्रयोजनं। किन्तु शेषे षष्ठी इत्यनेनैव सूत्रेण अत्र षष्ठी विभक्तिः एषु स्थलेषु एतद् सूत्र प्रतिपाद्य प्रयोजनेषु षष्ठी सूत्रेण इति षष्ठी विभक्तिः भवितुमर्हति। एतेषां सूत्राणां किमपि प्रयोजनं न प्रतिभाति। यद्यपि तथापि अस्ति किमपि प्रयोजनं, तच्च प्रयोजनमस्ति यत् सत्यं शेषे षष्ठी इत्यनेन सूत्रेण षष्ठी विभक्तिः भवितुमर्हति। एतेषां सूत्राणां वैयर्थ्यम्। अतः वैयर्थ्यपतिभिया कल्प्यते तत्तद् सूत्रवैयर्थारम्भ सामर्थ्यात् कल्प्यते यदत्र षष्ठ्याः लुक् न भवति। अलुक प्रकरणे षष्ठ्याः लुक् न भवति। अर्थात ज्ञो अविदर्थस्य करणे इत्यनेन सूत्रेण अधिगदर्थ येषां कर्मणि इत्यनेन सूत्रेण क्रियाः प्रतीयतने इत्यस्माद् सूत्राद् वा यत्र षष्ठी विभक्तिः भवति तत्र सत्यपि षष्ठी समासे अलुक न भवति षष्ठ्याः। इदमेव प्रयोजनम्, इदमेव तात्पर्यम् अयेभिः सूत्रैः षष्ठी विधानस्य। अग्रिमं सूत्रं विद्यते रुजार्थानां भाववचनानाम्
अज्वरेः। तो रुजार्थानां रुजा किं भवति? रुजा भवति पीड़ा। तो रुजार्थानां अर्थात पीड़ार्थकानां, रुजार्थानां रुजः रुजा एव अर्थः यस्य सः रुजार्थः तेषां रुजार्थानां। तो रुजार्थान रुजा इत्यत्र रुजा शब्दस्य अर्थः विद्यते पीड़ा इति। भाववचनानाम् अज्वरेः। अत्र भाववचनानां वचन शब्दे लिट् प्रत्ययः अस्ति कर्तरि वक्ति वक्ति इति वचनः। वक्ति इति वचनः कर्मणि नहीं कर्तरि लिट् प्रत्ययः। भाववचन भाव शब्दः क्रियावाचकः भवति। तो यदि भाव शब्दः क्रियावाचकः तदा धातोः सर्वत्र धातोः क्रियावाचकत्वं न कुत्रापि धातुः क्रियावाचकत्वं न कुत्रापि व्यभिचरति। सर्वत्र धातोः अर्थः क्रियावाचकः भवत्येव। तर्हि भाववचनम् इत्यत्र वचन शब्दस्य किं तात्पर्यं? वचन शब्दस्य किमर्थम् उपादानं क्रियते? तदा अत्र इदं ज्ञातव्यं यदत्र भाववचन शब्देन भावार्थकाः ये प्रत्ययाः तेषां प्रत्ययानां ग्रहणं कर्तव्यम्। अथ एवञ्च भावार्थक यः प्रत्ययः तत्प्रत्ययेन निष्पन्नानि या तत्तत्प्रत्ययेन निष्पन्नानि यानि प्रातिपदिकानि तस्मिन् यदि अन्वयः तेषु प्रातिपदिकेषु यस्य अन्वयः तत्र षष्ठी विभक्तिः। किन्तु एवमपि अर्थः नास्ति। स च अर्थः कः इति स्वयमेव ग्रन्थकारः कथयति। भावकर्तृकाणां ज्वरवर्जितानां। तो भावकर्तृकाणां अतएव उक्तं भावकर्तृकाणां ज्वरवर्जितानां रुजार्थानां कर्मणि। अर्थात पीड़ार्थकाः ये धातवः तद्धात्वर्थक्रिया निरूपितं यद् कर्मत्वं तस्मिन् कर्मणि से षष्ठी स्यात्। अर्थात कर्मणः संबंध विवक्षायां षष्ठी विभक्ति भवति। किंतु कदा? यदा रुज धातोः कर्ता भाव प्रत्यय निष्पन्नं प्रातिपदिकं भवति चेत् रुज धातोः कर्तृत्वं यदा भाव निष्पन्न प्रातिपदिकार्थे विद्यते तदा एव अनेन सूत्रेण षष्ठी यथा चोरस रोगस रुजा इति। तो रुज रोगः इत्यत्र रुज धातोः घञ् प्रत्यय कृते सति कर्तरि रूपे अर्थे घञ् प्रत्यय कृते सति रोगः इति शब्दः निष्पद्यते। रुज धात्वर्थ क्रिया निरूपितं कर्तृत्वं भावार्थक घञ् प्रत्ययेन निष्पन्ने प्रातिपदिके रोग इति प्रातिपदिके विद्यते। अतः रुज धात्वर्थ क्रिया निरूपितं यत्र कर्मत्वं चौर शब्दे तस्य कर्मणः शेषत्वेन विवक्षायाम् अत्र षष्ठी विभक्ति ही जाता। तो चौरस्य रुजा रोग शब्दात् षष्ठी विभक्ति ही कर्तृकर्मणोः कृति इत्यनेन सूत्रेण भवति। यतो हि रुजा इति कृदन्त शब्दः। अतः तत्कृत योगे रोगस्य रोगपदार्थस्य कर्तृत्वेन तत्र अन्वयः। अतः अत्र कर्तृकर्मणोः कृति इत्यनेन सूत्रेण षष्ठी चौरस्य रोगस्य रोजा इति। अज्वर अग्रे किमस्ति? अज्वरि संताप्योरिति वाच्यम्। अज्वरि यः ज्वरभिन्नः विद्यते अथ च असंताप्योः नहीं संताप्यो इति वाच्यं। संताप अर्थेपि षष्ठी विभक्ति भवति। तदेव लिखितं रोगस्य चौरज्वरः चौरसंतापो वा। अर्थः किमस्ति? रोगकर्तृकं चौरसंबन्धि ज्वरादिकं। किं लिखितं? रोगकर्तृकं चौरसंबन्धि ज्वरादिकं। तो रोगकर्तृकम् इत्यनेन कथनेन किं तात्पर्यं? तो रोगकर्तृकम् इत्यनेन कथनेन
इदमेव तात्पर्यं विद्यते यदत्र रुज धात्वर्थ क्रिया निरूपितं कर्तृत्वं भाव प्रत्यय निष्पन्ने प्रातिपदिके विद्यते इति सम।